ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ತಾಯಿಯನ್ನು ಎಲ್ಲಾ ದೇವರು ಮನುಷ್ಯರು ಮತ್ತು ರಾಕ್ಷಸರು ಆರಾಧಿಸುತ್ತಾರೆ ಅಂದರೆ ಪೂಜಿಸುತ್ತಾರೆ ಇವತ್ತು ವೈಶಾಖ ಮಾಸದ ಶುಕ್ರವಾರ ಹಾಗೂ ಇವತ್ತು ವಜ್ರಯೋಗವು ಶುಕ್ರವಾರದ ದಿನ ಬಂದಿದೆ ಈ ವಿಶೇಷ ಶುಕ್ರವಾರ ನಾವು ಈಶ್ವರ ದೇವರು ಬರೆದ ಶ್ರೀ ಭದ್ರಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಈಶ್ವರಕೃತ ಶ್ರೀ ಸಿದ್ಧಲಕ್ಷ್ಮೀ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಜೀವನದಲ್ಲಿ ದರಿದ್ರತೆ ಬರುವುದೇ ಇಲ್ಲ ಎಂದು ಈ ಮಂತ್ರದಲ್ಲೇ ಹೇಳಲಾಗಿದೆ ಪ್ರಾಣಿ ಅಂದರೆ ಎಲ್ಲ ಜೀವಗಳಿಗೆ ಈ ಮಂತ್ರ ಹಿತಕರ ಫಲಗಳನ್ನು ಅಂದರೆ ಶುಭ ಫಲಗಳನ್ನು ಕೊಡುತ್ತದೆ ಧನಧಾನ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ದುರ್ಗತಿ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಸುಖ ಜೀವನದಲ್ಲಿ ಪ್ರವೇಶಿಸುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಅಜೀರ್ಣದಿಂದ ಹೊಟ್ಟೆ ನೋವು ಮತ್ತು ಹೊಟ್ಟೆ ಉಬ್ಬರವಾಗಿದ್ದರೆ ಈ ಮನೆ ಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಸೀಬೆ ಹಣ್ಣಿನ ಗಿಡದ ಚಿಗುರಲೆ ಒಂದು ತುಂಡು ಹಸಿ ಶುಂಠಿ ಕಾಲು ಚಮಚ ಜೀರಿಗೆ ಮತ್ತು ಸೈಂಧವ ಲವಣವನ್ನು ಒಟ್ಟಿಗೆ ಸೇರಿಸಿ ಕಚ್ಚಿ ತಿನ್ನಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಅಜೀರ್ಣದಿಂದ ಉತ್ಪತ್ತಿಯಾದ ಹೊಟ್ಟೆ ನೋವು ಮತ್ತು ಹೊಟ್ಟೆ ಉಬ್ಬರ ಗುಣಮುಖವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಿ ಭದ್ರ ಲಕ್ಷ್ಮಿತಾಯಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಈಶ್ವರೇಣ ಕೃತಂ ಸ್ತೋತ್ರಂ ಪ್ರಾಣಿನಾಮ್ಹಿತಕಾರಕಂ ಸ್ತುವಂತು ಬ್ರಾಹ್ಮಣಾಃ ನಿತ್ಯಂ ದാരിದ್ರಂ ನಚಬಾಧತೇ ಈಶ್ವರೇಣ ಕೃತಂ ಸ್ತೋತ್ರಂ ಪ್ರಾಣಿನಾಮ್ಹಿತಕಾರಕಂ स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनाम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकं स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकं स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यम् न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनाम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यम् न च बाधते ईश्वरेण कृतम् स्तोत्रम् प्राणिनाम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यम् न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकं स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यं दारिद्र्यं न च बाधते ईश्वरेण कृतं स्तोत्रम् प्राणिनां हितकारकम् स्तुवन्तु ब्राह्मणाः नित्यम् दारिद्र्यम् न च बाधते